头。 TV. त्वमेव त्वमेव विद्या त्रविण् त्वमेव त्वमेव सर्वं मम देवदेव कायेन वाचा मनसेन्द्रियैर्वा बुध्यात्मना वा प्रकृतिस्वभावात् करोमि सकल परस्मै नारायणायति समर्पयामि अचुतं केश्वं राम नारायणम् कृष्णदामोदरम् वासुदेवं हरि श्रीधरं माधवं गोपिका वल्लभं जानकीनायकम् रामचन्द्रं भज हरे राम हरे राम राम कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे गणपतिं हवामहे कविन् कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आ सीदसादनम् यज्ञेन देवास्तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः यत्र पूर्वे साध्या सन्ति देवाः ॐ राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामा कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ स्वस्ति साम्राज्यं भौज्यं स्वाराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायी स्यात् सार्वभौमः सार्वायुष आन्तादापरार्धात् पृथिव्यै समुद्रपर्यन्ताया एकराळिति तदप्येषोको भिगीतो मरुतः परिवेष्टारो मरुत्तस्या वसन् गृहे आविक्षितस्य कामप्रे विश्वे देवा इति